ओम श्री गुरुभ्यो नमः। हरिः ओम। अनश्वो जातो अनभेषु रुक्थ्यो ओ रथस्त्रिचक्रः परिवर्तते रजाः महत्तद्वो देव्यस्य प्रवाचनन्द्यामृभवः पृथिवीं यच्च पुष्यथा रथं ये चक्रुः सुवृतं सुचेतसो विह्वरन्तं मनसस्परिध्यया तान् ऊन्वा अस्य सवनस्य पीतय आवो वाजारुभवो वेदयामसे तद्वो वाजारुभवः सुप्रवाचनं देवेषु विभ्वो अभवन्महित्वनं जिव्रे यत्सन्ता पितरा आसनाजुरा पुनर्युवा नाचरथा आयतक्षथा एकं विचक्रचमसञ्चतुर्वयन्निश्चर्मणो गामरिणीतधीतिभिः अथा देवेष्वमृतत्वमानशसृष्टे वाजा आरुभवस्तद्व उक्थ्यम् ऋभुतो रयिः प्रथमश्रवस्तमो वाजश्रुता सोऽयमजे जनन्नराः विभ्वतष्टो विदथे एषु प्रवाच्यो यन्दे वासोऽवथा स विचर्षणिः स वाज्यर्वासऋषिर्वचस्य या सशूरो अस्तापृतनासु दुष्टराः स रायस्पोषं स सुवीर्यं दधेयं वाजो विभ्वान्नृभवो यमाविषुः श्रेष्ठं वः पेशो अधिधाय दर्शतं स्तोमो वाजा ऋभवस्तञ्जुजुष्टना धीरा आसो हिष्ठा कवयो विपश्चितस्तान् व एना ब्रह्मणा वेदयामसे यूयमस्मभ्यन्धिषणाभ्यस्परिविद्वांसो विश्वानर्याणि भोजना द्युमन्तं वाजं वृषशुष्ममुत्तममानो रयिमृभवस्ततक्षतावयाः इह प्रजामिह रयिं रराणा इह श्रवो वीरवत्तक्षतानः येन वयं चितयेमात्यन्यान्तं वायं चित्रमृभवो ददानः। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।